तस्मिन् राजानमधिविष्टजेपमिति तस्मिन् राजानमधिविष्टजेपमिति तस्मिन् राजानमधिविष्टजेपमिति तस्मिन् राजानमधिविष्टजेपमिति तस्मिन् राजानमधिविष्टजेपमिति ते अस्मै सर्वे कश्चपाज्योतिर्लभन्ते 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 तां सोमः कश्चपादधिनिर्धमति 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 भ्रष्टाकर्मकृति वैवम् भ्रष्टाकर्मकृति वैवम् भ्रष्टाकर्मकृति वैवम् भ्रष्टाकर्मकृति वैवम् भ्रष्टाकर्मकृति वैवम् प्राणो जीवानीन्द्रियजीवानि प्राणो जीवानीन्द्रियजीवानि प्राणो जीवानीन्द्रियजीवानि प्राणो जीवानीन्द्रियजीवानि प्राणो जीवानीन्द्रियजीवानि सप्तशीर्षण्याः प्राणाः सप्तशीर्षण्याः प्राणाः सप्तशीर्षण्याः प्राणाः सप्तशीर्षण्याः प्राणाः सप्तशीर्षण्याः प्राणाः सूर्या इत्याचार्याः सूर्या इत्याचार्याः सूर्या इत्याचार्याः सूर्या इत्याचार्याः सूर्या इत्याचार्याः अपश्चमहमेतान् सप्तसूर्याधिति अपश्चमहमेतान् सप्तसूर्याधिति अपश्चमहमेतान् सप्तसूर्याधिति अपश्चमहमेतान् सप्तसूर्याधिति अपश्चमहमेतान् सप्तसूर्याधिति पंचकर्णो वात्स्यायनः पंचकर्णो वात्स्यायनः पंचकर्णो वात्स्यायनः पंचकर्णो वात्स्यायनः पंचकर्णो वात्स्यायनः सप्तकर्णश्च प्लाक्षिः सप्तकर्णश्च प्लाक्षिः सप्तकर्णश्च प्लाक्षिः सप्तकर्णश्च प्लाक्षिः सप्तकर्णश्च प्लाक्षिः